ओम विष्णु अरविष्णु अरविष्णवः शुक्लांगं विष्णु सजीवनं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वं प्रशान्तये स्फुटे सकलकल्याणं बालनं दक्षजाति पुरुषोत्तमनित्यं भद्रामि शरणादि संकटग्रहधापाणि द्वारका निरुचित भुजिन्द पुण्डरीकाक्षयं रक्ष मां शरणागत हरि। ओम विष्णु अरविष्णु अरविष्णवः रदित्यादि एवं ब्रूत विधिविधशरण विशेषण विशिष्टायां पुण्यायां पुण्यचूत्कर्णस्य भूप्रदेशे आदरवासे कृष्णपक्षध्वनवन्तितयोः सूर्यवासरे नागस्य पुत्रस्य श्रीमान् उमेशचन्द्रस्य तस्याः नागस्य गोत्रस्य गोलकचन्द्रस्य तस्याः श्राद्धविद्यादिवससङ्घटितकाले भवन्तु पुरा পানি দিয়ে দেবেন। দুয়ারটিকে হাত থেকে খাওয়া দুটো ଏଠି ପାପଡ଼ିଟି ତଳେ ଲେଉଟେଇ ଦେବେ, ଓଲଟେଇ ଦେବୁ ପୁରା। ହଁ, ସବୁ ଖାଇବେ। ହଁ, ତାପରେ ଗୁଆ ଟିକେ ପରେ ଗୁଆଟି ରଖନ୍ତୁ। ଗୁଆ ପରେ 3 ଥର ଚାଉଳ। ओम अस्मिन् सिद्धे संकल्पमस्तु, शुभं भवतु, शुभं भवतु, शुभं भवतु। नमस्कार। आयुं देहि, जशं देहि, श्रियं देहि, त्वमेव च पुत्र गोत्रा दैवे गृहायत। এই গুয়াটি হাতে দেবো। अस्मिन् सिद्धे संकल्पमस्तु, शुभं भवतु, शुभं भवतु, शुभं भवतु। ओम विश्वदेवाय नमः। अवयामि विश्वदेवानुत्राय गच्छः। विश्वदेवाभ्य नमः। आसनप्रतिष्ठाय नमः। अर्घ्ये नमः। पुष्पाणि बहुशत विश्वदेवाभ्य नमः। पुष्पं समर्पयामि। चन्दनं। ओम विश्वदेवाभ्य नमः। अवामुत्राय गच्छाय नमः। गन्धर्वे नमः। विश्वदेवाभ्य नमः। धूपं प्रतिकृता वनस्पतिरसादपायं सुगन्धिगन्धमोत्रयम् आग्रे हसरदभानायं धूपं प्रतिगृहता। विश्वदेवाभ्य नमः। अभयामुत्राय गच्छाय नमः। आसनं नमः। पदासनं नमः। अर्घ्यं स्वाहा, धूपं स्वाहा। दीपं देखिए। दीपंति धनागम दीपंति परम ब्रह्म दीपंति राम दीपंति नमस्तुते। विश्वदेवाभ्य नमः। दीपं प्रतिगृहता।